अत्र प्रथमबिन्दुः पिता पठन्तं बालं दृष्ट्वा पृष्टवान्। अत्र दृश्य इति धातुः अस्ति, परन्तु अत्र पश्य इति भवति। बृहत् सूत्रम् अस्ति अत्र पाग्राद्मा, इदानीमेव सूचितवन्तः। ग्रूप् मध्ये अपि वीणा भगिनी प्रेषितवती। अनन्तरं जनाः वनं गच्छन्तं रामम् अवलोक्य, अव उपसर्गपूर्वकः लुक् धातोः अनन्तरं ल्यवन्तं रुदितवन्तः, रुद्दु धातोः बहुवचनं रुदितवन्तः। आरक्षकाः अपहरन्तम्, अपौ उपसर्गपूर्वकः कृ धातोः अरति। अनन्तरम् अत्र बद्धवन्तः, एतदपि बद्धु धातोः बहुवचनम्। इदानीम् अत्र चतुर्थबिन्दुः सुशीला भगिनी पठतु। सः पतन्तं बालं दृष्ट्वा हसितवान्। सः अस्मत् शब्द सर्वनाम न न न न, तद् शब्दः, तद् शब्द दकारान्तः पुल्लिङ्गः। तद् शब्दः प्रथमा एकवचनं। पतन्तं पत् धातु पतन्तं द्वितीय अकारान्त पुल्लिङ्ग द्वितीय एकवचनं शत्रान्तपदं। बालं अकारान्त पुल्लिङ्ग बाल शब्द द्वितीय एकवचनं। दृष्ट्वा दृश् धातु पश् धातु त्वान्तं धातु दृश्यरेव, दृश्य अनन्तरमेव अत्र परिवर्तनं भवति। दृश् धातु त्वान्तं। हसितवान् तव तु हस् धातु प्रथमा एकवचनम्। आम्, उत्तमम्। अग्रे वीणा भगिनी। व्याप्नुवन्तं मेघं दृष्ट्वा मयूराः नर्तितवन्तः। व्याप्नुवन्तं इस् शत्रु प्रत्यय द्वितीय विभक्ति एकवचन। मेघम इस् अकारान्त नपुंसकलिंग मेघ शब्दः द्वितीय एकवचन। दृष्ट्वा दृश् धातु त्वा प्रत्यय। दृशीर् इति धातु अस्ति अत्र। इर् इत् संज्ञावाच्या एकं वार्तिकम् अस्ति, इत्यनेन अत्र इर् इति भवति, अतः दृशी इति भवति। दृशी। अग्रे मयूराः अकारान्त पुल्लिंग मयूर शब्दः बहुवचन प्रथमा विभक्ति बहुवचन। उत्तमम्। नर्तितवन्तः नृत् धातु। उत्तमं, नृत् धातु बहुवचन प्रथमा पुरुष। व्याप्तवन्तं धातु किम् अस्ति? व्याप्लुरु, व्याप्लुरु इति अस्ति। सर्वत्र तिष्ठति, सर्वत्र अत्र प्रसारयति, सर्वत्र अत्र भवति इति अर्थे आगच्छति। अग्रे सुशीला भगिनी। धावन्तं मृगं रामः अनुसृतवान्। धावन्तं अकारान्त पुल्लिङ्ग धाव शब्द द्वितीय एकवचनं शत्रान्त। मृगं मृग अकारान्त पुल्लिङ्ग मृग शब्द द्वितीय एकवचनं। रामः अकारान्त पुल्लिङ्ग राम शब्द प्रथमा एकवचनं। अनुसृतवान् अनु धातु अनु उपसर्ग अनु उपसर्ग सृ धातु अनुसृतवान् प्रथमा एकवचनं। सृ सरति इति। अस्तु वीणा भगिनी अग्रे। नृत्यन्तं मयूरम् अवलोक्य सर्पाः पलायितवन्तः। नृत्यन्तम् इस् नृत् शब्दः शत्रु प्रत्यय प्रथमा विभक्ति द्वितीय विभक्ति एकवचन। मयूरम् इस् अकारान्त पुल्लिंग मयूर शब्दः द्वितीय विभक्ति एकवचन। अवलोक्य अव उपसर्ग लुक् धातु लबन्तं सर्पाः लेबन्तं झटिति नागतवती। पूर्णं लेबन्तस्थाने किम् आसीत्? I didn't understand. लबन्तं स्थाने लेप् अस्ति खलु, परन्तु पूर्वं लेप् स्थाने किम्?
आसीत् पास्ट टेन्स न तत्र यत्र यत्र ल्यबन्तम् आगच्छति तत् पूर्वं त्वा प्रत्ययमेव अस्ति त्वा त्वा प्रत्ययं प्रत्यय त्वा एव परिवर्तनं भवति ल्यबन्तम् इति उपसर्ग अस्ति चेत् मनसि लप् मनसि स्थापयतु त्वा एव त्वा ल्यबन्तम् इति प्रत्यय एकक एतत् तु पृथक् सूत्रमस्ति एकनिमिषम् त्वान्तं लुक् धातु त्वान्तं कति अस्ति महोदय? What does happen? How do you say twantam for look? एकनिमिषम् अहम् एतत् ल्यप् सूत्रम् अत्र पश्यतु समासे नै पूर्वे त्वा ल्यप् त्वा एव ल्यप् इति भवति एतत् सूत्रमस्ति एतदपि चित्रं स्वीकरोतु ग्रूप् मध्ये प्रेषयतु समासे नै पूर्वे त्वा एव ल्यप् इति परिवर्तनं भवति एतत् पठतु सुशीला भगिनी Please remove that highlight, Mahodaya. I can't read them. You can do it. No, I'm saying you remove that blue color, what you have written there, because I can't keep. Okay, I'll remove it. इदानीं पठतु प्रकृत्या प्रहृत्य प्रकृत्य प्रहृत्य अत्र पूर्वम् एतत् पठतु महोदय blue color you have to remove. निष्कासयामि समासे अनञ् पूर्वे त्वा इत्येतस्य लेबत्ययामादेशो भवति आदेशो भवति अयम् आदेशः भवति अत्र आदेशः त्वा इत्यस्य एव ल्यप् इति आदेशः भवति एतत् सूत्रेण एव नै समासे नै समासं नास्ति अत्र धर्मः इति अस्ति चेत् धर्मः अस्ति अत्र नै समासः किम् अधर्म उत्तमम् अधर्म एव अधर्मः नै समासः यत्र यत्र अत्र नै समासे अत्र नै समासं नास्ति एव तत् स्थाने त्वा इति प्रत्ययम् आगच्छति चेत् तत्र लेबन्तं भवति समासे नै पूर्वे त्वा ल्यप् एतत् सूत्रेण एव इदानीम् अत्र अवलोक्य सर्पाः अकारान्त पुल्लिङ्ग सर्पशब्दः प्रथमा विभक्ति बहुवचन पालयितवन्तः पलायितवन्तः पल् शब्दः पलायित बहुवचन महोदय लुक् धातु त्वान्तं what is it? न अत्र अव उपसर्गपूर्वकः लुक् धातु लोक्य अवलोक्य अत्र उकारः लुक् इति उकारः अस्ति खलु अत्र उकारस्य स्थाने ओकारः भवति अतः तत्र लोक्य इति भवति I am asking अवलोक्य is लेबन्धम् त्वान्तं how will it come I am asking अवलोकित्वा अवलोकित्वा ओके तत् स्थाने एव अवलोक्य इति आगच्छति ओके अग्रे सुशीला भगिनी पठतु नवनीतं चोरयन्तं कृष्णं गोपी बत्सिर्तवतौ बत्सितवती स्कोल्डिंग ओके नवनीतं चोरयन्तं नवनीतं नवनीतः अकारान्त पुल्लिङ्ग द्वितीय नवनीत शब्द द्वितीय एकवचनं चोरयन्तं शत्रु प्रत्यय चूर् धातु उत्तमं चूर् धातु एव उकारस्य स्थाने ओकारः अतः एव चोर् इति भवति चूर् धातु
द्वितीय एकवचनं शत्रान्तं from कृष्णं अकारान्त पुल्लिंग कृष्ण शब्द एकवचन द्वितीय विभक्ति द्विवचनं गोपी द्वितीया विभक्ति एकवचनं द्वितीय व्यक्ति एकवचनं गोपी स्त्री इकारान्त स्त्रीलिंग गोपी शब्द प्रथमा एकवचन उत्तमम् and भर्त्सितवती भर्त्सु धातु आमां भर्त्स् धातु स्त्रीलिंग प्रथमा एकवचन तवतु प्रत्ययं खलु आम् तवतु प्रत्ययः अग्रे वीणा भगिनी 9 अर्चयन्तं भक्तं देवः अनुगृहीतवान् अर्चयन्तं इस् अर्च धातु अकारान्त पुल्लिंग शत्रान्त पदं भक्तं द्वितीया विभक्ति भक्तं इस् भक्त अकारान्त पुल्लिंग भक्त शब्दः द्वितीया एकवचन देवः प्रथमा अकारान्त पुल्लिंग देव शब्दः प्रथमा एकवचन अनुगृहीतवान् अनु उपसर्ग गृह धातु तवतु प्रत्यय उत्तमम् सुशीला उत्तरम् अजानन्तं छात्रं गुरुः उत्थापितवान् अजानन्तं मीन्स् मीनिंग अजानन्तं जानन्ति खलु अजानन्तम् ओके अजानन्तम् ओके उत्तरम् अकारान्त पुल्लिंग उत्तर शब्द द्वितीय एकवचन अजानन्तम् अजानन्तं सो ज्ञा धातु अ प्लस उत्तरम् एकनिमिषम् उत्तरम् इति अस्ति खलु अत्र नपुंसकलिंग ओके अकारान्त नपुंसकलिंग उत्तरम् अनन्तं नपुंसक प्रथमा एकवचनम् एकनिमिषम् उत्तरम् अत्र नपुंसकलिङ्गमेव ओके अग्रे पठतु उत्तरम् अ उपसर्ग ज्ञा धातु द्वितीय शत्रान्तं द्वितीय एकवचनं छात्रम् अकारान्त नपुंसक छात्रः अकारान्त पुल्लिंग छात्र शब्द द्वितीय एकवचनं गुरुः उकारान्त पुल्लिंग प्रथमा एकवचनं गुरु शब्द प्रथमा एकवचनं उत्थापितवान् तवतु उत् धातु उत्थापिता इदानीमेव गुरु मध्ये अस्ति पश्यतु अत्र उत्थापितवान् स्था धातु ओके स्था धातु अग्रे वीणा भगिनी गायन्तं गायकं जनाः प्रशंसितवन्तः गायन्तं गा गा शब्दः अकारान्त गी गै धातोः पाठ पाठतिल्ल्या सिंगिंग गी गै धातोः गै धातु शत्रान्तपदं द्वितीया एकवचन गायकम् इस् अगेन गै धातु द्वितीया एकवचन जनाः इस् अकारान्त पुल्लिंग जन शब्दः प्रथमा एक बहुवचन प्रशंसितवन्तः प्रशंस धातु बहुवचन सुशीला विषयं स्मरन्तं भाषणकारं दृष्ट्वा सर्वे हसितवन्तः कुत्र पठति 12th one no in this book क्रीडतः the sentence is not in this Bhavan next is there Bhavan क्रीडतः that is there क्रीडतः बालकान् पश्यतु okay Bhavan
भूधातु भवत् आम् आम् सॉरी आम् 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 भवत् शब्दः भवत् शब्दः प्रथमा एकवचनं क्रीडतः क्रीडधातु प्रथम क्रीडतः ता प्रत्यय ता प्रत्ययं परन्तु वचनं किं पुरुषं किम् पुल्लिंग प्रथमा एकवचनं and balaka क्रीडतः पुल्लिंग शब्द है ना क्रीडता क्रीडता भवति भवतः क्रीडतः द्विवचनं प्रथमपुरुष द्विवचनम् अतः सर्वदा किं वक्तव्यं द्विवचनम् सर्वदा मनसि किं तिष्ठेत् चेत् अत्र भव इति शब्दमस्ति खलु भूसतायाम् इति अत्र पूर्णतया नव प्रथमपुरुष मध्यमपुरुष उत्तमपुरुष कोऽपि वक्तुं शक्यते वा नव नवति भवति नवति वदतु झटिति वदतु नवति न एकनिमिषं भूसतायम् इति धातोः प्रथमपुरुष एकवचनं किम् भवान् भवन्तौ भवन्तः न न न प्रथमपुरुष भवत् one second भवति just coming भवति भवतः भवन्ति भवसि भवति भवतः भवन्ति भवसि भवतः भवतः भवामि भवावः भवामः सर्वदा अत्र मनसि स्थापयतु स्मरणं करोतु इदानीं क्रीडतः किम् अभवत् अत्र क्रीडतः वदतु भवति भवतः तदेव न क्रीडतः मध्यम पुरुष न भवति भवतः भवन्ति ओके भवति भवतः प्रथम तकारः अतः तत्र क्रीडतः क्रीडतः so it should be द्वितीय द्विवचन प्रथमपुरुष द्विवचनं प्रथमपुरुष द्विवचन परन्तु अत्र बालकान् बहुवचन अस्ति अत्र किं भवति तः इति प्रत्ययः बहुवचने आगच्छति किमर्थं चेत् तत्र बालकान् इति अस्ति बालकान् बहुवचन अस्ति पश्यतु तावदेव अग्रे पठतु तूष्णीं तिष्ठतः कर्मकरान् यजमानः आक्षिप्तवान् तूष्णीं तिष्ठतः तूष्णीं is calm okay अव्यय without saying anything तूष्णीम् इति एतत्तु अव्ययपदम् तिष्ठतः स्था धातु इत प्रत्यय प्रत्यय कर्मकरान् is अकारान्त पुल्लिंग कर्मकर शब्दः बहुवचन द्वितीया विभक्ति बहुवचन यजमानः is यजमान अकारान्त पुल्लिंग यजमान शब्दः प्रथमा एकवचन आक्षिप्तवान् is तवतु प्रत्यय is उपसर्ग क्षिप् धातोः तवतु प्रत्यय 14 अस्ति सुशीला पठतु महोदय it is in my book it is given instead of what you say yajaman it is given swami now then what swami is ikaranta pullinga okay and swami shabda only अस्तु 14 पठतु अतः एव मया प्रेषितम् सम्यक् उत्तरं वदत is that the lesson is that the sentence Sabina महोदय सम्यक् वदतः बालकान् सम्यक् उत्तरं वदतः बालकान् आचार्यं श्लाघितवान् आचार्यः sorry I can't read properly श्लाघितवान् सम्यक् I don't know what it is महोदय it is अव्ययम् उत्तमम् उत्तरं
अकारान्त पुल्लिङ्ग उत्तरशब्द द्वितीया उत्तरम् इदानीमेव दृष्टवन्तः खलु नपुंसकलिङ्गम् नपुंसकलिङ्ग ओ उत्तरं द्वितीया एकवचनं वदतः अकारान्त पुल्लिङ्ग वद शब्द प्रत्यय प्रथम पुरुष देन् बालकान् बालक शब्द अकारान्त पुल्लिङ्ग बालक शब्द द्वितीया एकवचन बहुवचन आचार्यः अकारान्त पुल्लिङ्ग आचार्य शब्द प्रथमा एकवचनं श्लाघितवान् श्लाघातु श्लाघ धातु तवतु प्रत्यय प्रथमा एकवचनं अस्तु वीणा वेदं रक्षतः पंडितान् को वा न मानयति वेदम् अकारान्त नपुंसकलिङ्ग वेद शब्दः द्वितीया एकवचन रक्षतः रक्ष धातु इतः प्रत्यय पंडितान् अकारान्त पुल्लिङ्ग पंडित शब्दः द्वितीया विभक्ति बहुवचन को इज कः प्रथमा एकवचन कः शब्दः अत्र मकारान्तः पुल्लिङ्गः किं शब्दः ओके मकारान्त पुल्लिङ्ग किं शब्दः कः इति प्रथमा विभक्ति वा इज अव्यय न is also अव्यय मानयति is मान धातु प्रथम पुरुष एकवचन एतत्तु मानयति इति निजन्तम् अस्ति अत्र निजन्तपदम् अत्र मान् इति मेषर्मेण्ट् इति विषये अस्ति अस्तु अग्रे सा गतवती वा सुशीला आम् महोदय आगतवती निन्दन्तः दुर्जनान् जनाः दूरीकुर्वन्ति निन्दन्तः निन्द धातु प्रत्यय पुल्लिङ्ग प्रत्यय दुर्जनान् अकारान्त पुल्लिङ्ग दुर्जन शब्द द्वितीया बहुवचनं जनाः अकारान्त पुल्लिङ्ग जन शब्द प्रथमा बहुवचनं दूरीकृतवन्ति कुर्वन्ति कृ धातु दूरीकुर्वन्ति अत्र निस् निर् दुस् दुर् एतत् सर्वाणि पदं किम् अस्ति उपसर्गाः खलु अत्र कृ धातु उत्तमं दुर् उपसर्गपूर्वकः कृ धातोः लट्लकार बहुवचनं प्रथमपुरुष बहुवचनम् उत्तमम् अग्रे वीणा विषयं स्मरन्तं भाषणकारं दृष्ट्वा सर्वे हसितवन्तः विषयं विषय अत्र विषयः अपि अस्ति विषयमपि अस्ति विषयं द्वितीया एकवचन स्मरन्तं शब्दान्तपदं स्मृ धातु द्वितीया एकवचन भाषणकार अकारान्त पुल्लिङ्ग भाषणकार शब्दः द्वितीया एकवचन दृष्ट्वा इस् दृशी धातु त्वा प्रत्यय सर्वे इस् सर्वे प्रथमा बहुवचन हसितवन्तः इस् बहुवचन हस् धातु इट इज हसितवन्तः अग्रे सुशीला भगिनी न्यायम् अनुसरतः अधिकारिणः सर्वे आद्रियन्ते
न्यायम् अकारान्त पुल्लिंग न्याय शब्द द्वितीया न्यायं न्याय न्यायः न्यायं न्यायः न्यायः अपि अस्ति न्यायं द्वितीया द्वितीय एकवचनम् अनुसरतः अनु उपसर्ग सृ धातु उत्तमं सृ धातु सरति इति सृ धातु त प्रत्यय पुल्लिंग अधिकारिणः इकारान्त पुल्लिंग इकारान्त पुल्लिंग अधिकरण शब्द अधिकारी शब्द प्रथम विभक्ति प्रथम एक बहुवचन सर्वे सर्व शब्द अकारान्त पुल्लिंग सर्व शब्द सर्वनाम शब्द एतत् सर्वनाम शब्द इस् अत्र मुख्यम् अस्ति सर्वनाम इट् इस् सर्वनाम शब्दम् एतत् सर्वाणि शब्दमञ्जरी पुस्तकम् अस्ति वा भवत्याः समीपे तत्र पश्यतु सर्वनाम शब्दः द्वितीय बहुवचन आद्रियन्ते आ उपसर्ग दृ धातु आद्रियन्ते बहुवचनम् अग्रे लिखतः छात्रान् मा आह्वय लिखतः इस् लिक् धातु इत प्रत्यय प्रथमा एकवचन प्रथमा बहुवचन छात्रान् इस् प्रथम एकवचनमेव ओके प्रथमा एकवचन छात्रान् इस् अकारान्त पुल्लिंग छात्र शब्दः द्वितीया बहुवचन मा इस् अव्यय अव्ययं मा इति अव्ययं वा माता एव खलु मा मा न I thought it is न I thought it is don't call don't एतदपि अस्ति अत्र लिखतः छात्रान् मा आह्वय मा अत्र अव्ययपदमेव आह्वय इस् धातु इस् लेबन्तं धातु इस् भ्रू व्यक्तायां वाचि इति अस्ति आहु धातु एव आह्वय सुशीला मार्गं पृच्छन्तं पान्थं प्रति मार्गं दर्शितवान् मार्गं मार्गान्त पुल्लिंग मार्ग शब्द द्वितीय एकवचन पृच्छन्तं धातु पृच्छ धातु शत्रु प्रत्यय द्वितीय बहुवचनं नो पृच्छन्तं एकवचनं पृच्छन्तं पान्थम् अकारान्त पुल्लिंग पान्थ शब्द द्वितीय एकवचनं पान्थ नास्ति पति पति एव शब्दम् इकारान्तः पुल्लिङ्गः पति शब्दः ओके पति शब्दः पतिन् नकारान्त पुल्लिंग पतिन् शब्द नकारान्त पुल्लिंग नकारान्त पुल्लिंग पतिन् शब्द द्वितीय एकवचनं प्रति अव्ययम् मार्गम् again अकारान्त पुल्लिंग मार्ग शब्द द्वितीय एकवचनं दर्शितवान् दृश्य धातु तवतु प्रत्यय प्रथमा एकवचनं दर्शितवान् इति प्रथमम् अत्र निच् आगत्य अनन्तरमेव तवतु प्रत्ययम् आगत्य दृश्य धातु भवती एव पठतु एकनिमिषम् वीणा पठतु okay neuter gender first and second case we already know that the word patan is in masculine gender. This word becomes patat in neuter gender. First and second cases of neuter gender are different from those of masculine gender. From third case onwards, the forms of neuter gender and masculine gender are same. In the following sentences, first and second cases of neuter gender are used. एकनिमिषम् अत्र लिखतः छात्रान् एव खलु लिखतः छात्रान् लिखतः छात्रान् अत्र बहुवचने भवति मा आह्वय
मा इदानीम् अत्र पठन् इति अस्ति मैस्कुलिन् जेण्डर्, पठत् इति अस्ति न्यूटर् नपुंसकलिङ्ग. Oh, लिखत् is लिखतः is बहुवचनं there. आम्. Okay. छात्रान् इति अस्ति खलु. आम्. Might be they are writing परीक्षा. अत्र लिखतः छात्रान् मा आह्वय. इदानीम् अत्र पठन् इति पुल्लिङ्गम् अस्ति, पठत् इति नपुंसकलिङ्गं भवति. Third case onwards, the forms of neuter gender and masculine gender are same in the following sentences. First and second sentences of neuter gender are used. अत्र उपरि पश्यतु. इदानीम् अत्र प्रथमा विभक्ति. अत्र उद्याने पुष्पं विकसत् अस्ति इति अस्ति खलु. विकसत् किमर्थम् अत्र विकसत् इति भवति? पुष्पम् इस् नपुंसकलिङ्ग. अतः शत्रान्तं तत्र विकसत् नपुंसकलिङ्ग भवति. अस्ति. इदानीम् अत्र प्रथमा विभक्ति अग्रिमवर्गे वयं द्रष्टुं शक्यते एव. मङ्गलश्लोकं वदतु. सहना वदतु विषये एतत् वदतु. सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै. ओम शांति शांति शान्तिः. हरि ओम. धन्यवादः. But